शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदा विष्णु त्रिविक्रमा वामना श्रीधरा ऋषिकेशा प्रजन्मा अनिरुद्धा पुरुषोत्तमा अधोक्षजा नारसिंहा। हरये श्रीकृष्णाय नमः। हरि ओम। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिप्रज्ञानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। पाहि मां। श्री विष्णु सहस्रनाम स्तोत्र पारायण। हरि ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्विरदवक्त्याद्ध्या पारिषद्ध्या परश्रुतं विघ्नं निघ्नन्ति सततं विश्वस्यैनं तमाश्रये। व्यासं वसिष्ठनप्तारां शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ओम नमो विष्णवे प्रभविष्णवे। श्री वैशंपायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषतः। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्च्यन्तं प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुजन्म संसारबन्धनात्। श्रीभीष्मोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषस्ततसो स्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायनं स्तुवन् नमस्तश्च यजमानश्च मेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिको भवेत्। ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतमहोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्तया पुण्डरीकाक्ष स्तवैरच्चे नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मः परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो व्यवक्तितः। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्चिन् प्रलयं चान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं ये शृणुपापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। विष्णोर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्ट तथा देवः भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं शक्तिदेवैकिनन्दनः त्रिषामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अथ पूर्वन्यासः। अस्य श्री विष्णोर्दिव्यसहस्रनाम स्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतोऽंशोद्भवो भानुरिति बीजं देवकी नन्दन स्रष्टेति शक्तिः उद्भवक्षोभणे देव इति परमो मन्त्रः। शङ्खभृन्नन्तिकी चक्रीति कीलकं सान्द्रगन्वामगदाधर इत्यस्तं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिशामा सामकः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः। श्री विश्वरूप इति ध्यानम्। श्री महाविष्णुं कैङ्कर्यरूपे सहस्रनाम जपे विनियोगः। हरिः ओम। करन्यासः। विष्णुं विष्णुं वषट्कारम् इत्यं गुष्टाभ्यां नमः।
अमृतां सोद्भवो भानुरिति तर्जनीभ्यां नमः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मेति मध्यमाभ्यां नमः सुवर्णबिन्दुरक्षोभ्य इति अनामिकाभ्यां नमः निमषो निमिषहस्त्रवीतिः कनिष्ठाकाभ्यां नमः रथाङ्गपाणिरक्षोभ्यः इति करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः सुव्रतः सुमुखः सूक्ष्म इति ज्ञानाय हृदयाय नमः सहस्रमूर्तिं विश्वात्मा इति ऐश्वर्याय शिरसे स्वाहा सहस्रांशी सप्तजिह्वा इति शक्तिके शिखायै वषट् त्रिसामासामगत्सामेति बालाय कवचाय हूँ रथाङ्गपाणिरक्षोभ्य इति नेत्राभ्यां वौषट् शास्त्रगन्धा गदाधर इति वीर्याय अस्त्राय फट् ऋतुसुदर्शनकाल इति दिग्बन्ध पंचपूजां लं पृथिवी तत्त्वात्मने गन्धं समर्पयामि हम आकाशतत्त्वात्मने पुष्पैः समर्पयामि यं वायु तत्त्वात्मने धूपम् आग्रापयामि रं तेजस्त्वात्मने दीपं दर्शयामि वं अमृततत्त्वात्मिकाय नैवेद्यं निवेदयामि सं सर्वतत्त्वात्मने सर्वोपचारपूजां नमस्कारान् समर्पयामि ध्यानम् क्षीरोदन्वप्रदेशे शुचिमणविलसत्सैकते मौक्तिकानां मालाकृतासनस्तस्फटिकमणिभैः मौक्तिकैमण्डिताङ्गः शुभ्रैरभ्रैररभ्रैरुपरिविरचितैर्मोख पीयूषवर्षैः आनन्दी पुनीया दरिदनिर्गदा शाङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिविनियत् सुरनीलचन्द्रशौर्यौ च नेत्रे कर्णावासां शिरोधौ मुखमसि दहनो यस्य वासो यस्मद्भिः अन्तस्थं यशस्विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते त्रिभुवनभूषव पुष्पं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभृज्ञानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोषिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं संहारवक्षस्थल कौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ओम् ओम श्री विष्णु सहस्रनाम स्तोत्रः ओम विश्वं विष्णुर्वषट्कारो भूतभव्यो भवत्प्रभुः भूतभूतभद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययपुरुषः साक्षी क्षेत्रयोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवपुरुषोत्तमः सर्वस्य वस्त्राणो भूतादिनिधिरव्ययः संभवो भावनो भर्ता प्रभो प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महाश्वनः अनादिनिधनो धाता विधाता धातुरुत्तमम् अप्रमेयो हृषिकेश पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्पृष्टा स्पष्टिस्तविरोध्रुवः अग्रहयः शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतस्त्रिकुब्धामा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतरात्मवान् सुरेशः शरणं शर्मः विश्वरेता प्रजाभवः अः संवत्सरो व्यालः प्रत्यक्षः सर्वदक्षिणः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरुच्युतः विश्वकपिलमये आत्मा सर्वयोगविनिःसृतः वसुमनां सत्यः समात्मा संमितः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा प्रभुः विश्वयोनि शुचिस्रवाः
अमृतशाश्वतस्त्राणो वरारोहो महातपः सर्वगः सर्वविद्वानं सर्वविश्वसैनो जनार्दनः वेदो वेदविदम्भ्यांगो वेदांगो वेदवित् कविः लोकाध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्भुजः भ्राष्णभोजनं भोक्ता सहस्रं जगदादिजतः अनघो विजयो जेतां विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशो रमोघः सुचिरोच्युतः अतीन्द्र संग्रह संगो विधा घृतात्मा नियमो यमः वेदो वेद्य सदा योगी वीरः माधवो मधुः अतीन्द्रयो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिद्वेष्वपुः श्रीमान् अमे आत्मा महाधिकृत् महेश्वासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धः गोविन्दो गोविदां पतिः मरीचि धर्मणो हंसः सुपर्णो भुजगोत्तमः हिरण्यशतपात् पद्मनाभः प्रजापतिः अमृत्यः सिंहः सन्धाता सन्धिमान् स्थिरः मजोदमर्षणः शास्ता विश्वतात्मा सुरारिः गुरुर्तमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषत्सग्नि वाचस्पतिर्वधारधिः अग्रणी ब्राह्मणे श्रीमान् न्यायो नीता समीरणः सहस्रमूर्ध्या विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः असंवत्सरको वह्नि रनिलो धरणीधरः सुप्रसादात् प्रसन्नात्मा विश्वभृद्विभुः सत्कर्ता सत्कृत साधुः जुहर्नो नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट शुचिः सिद्धार्थ सिद्धि संकल्पा सिद्धिद सिद्ध साधनः वृषाहि वृषो विष्णु वृषवर्पा वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तश्रुतिसागरः सुमुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो महाभद्रूपः सिपि विष्णुप्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः वृद्धस्प्रक्षाक्षरो मन्त्रः श्रुद्धांशु भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुसुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पवन पावनो नरः कामः कामकृत् कामः कामप्रत् प्रभुः युगदिग्वादो नैकमायो महासनः अदृश्य व्यक्तरूपश्च सहस्रजित् नन्दजित् इष्टो विशिष्टशिष्टैश्च शिखण्डी नृषभो वर्षः क्रोधो क्रोधकृत्कर्ता विश्ववाहं महिर्धरः अच्युत प्राणित प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानामप्रमत्त प्रतिष्ठितः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारासूरसौरजनीश्वरः अनुकूलसतावर्ता पद्मी पद्मनिवेक्षणः पद्मनाभो वीरेन्द्राक्षः पद्मगर्भशरीरभृत् महद्धिरुद्धो वृद्धात्मा महर्षो गरुडध्वजः अतुलः सरभो भीमः समज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समित्तञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरो सः महीधरो महाभागो वेगवानातिनमिताशनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परिधिः स्पष्टस्तुष्टपुष्टः सुवेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणद प्रणव पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षिजः ऋतुसदर्शनकाल परमेष्टि परिग्रह उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिवृष्णस्तविष्टोभु धर्मो यूपो महायगः महामखः नक्षत्रनेमि नक्षत्री क्षमक्षामः समिद्धनः यज्ञयुज्यो महेञ्जश्च ऋतुसत्रं सतां गतिः सर्वदर्शीं विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवर्ता सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुं विदारणः स्वापनस्त्वसो व्यापिनैकात्मा नैककर्मकृत् वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मी
सत्सक्षरमक्षरम् अविज्ञाता सहस्रांशो विद्यातां कृतलक्ष्मणः गभस्तिनि विश्वस्तस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो वो पितर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोपमोऽमृत सोमः पुरुषोत्तमः विनयोजय सत्यसंघो दासाहर सात्वतां पतिः जीवो विनियतां साक्षी मुकुन्दो मितविक्रमः हम भूरिदिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्षसंभ्यावो जितमित्रप्रमोदनः आनंदो नंदनो नंदः सत्यधर्मात्यविक्रमः महर्षि कपिलाचार्य कृतज्ञो मैदनीपतिः त्रिपीडस्त्रिसात्मयक्षो महाशृंगः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकांगदिः गुह्यो गभीरो गहनो गुप्तशङ्ख चक्रगदाधरः वेद्यसं वाङ्गोञ्चित कृष्णो दृढसङ्कर्षणोच्चितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहिष्णुं गतिसत्तमम् सुधन्वा खण्डकपरशुदारुणो द्रविणप्रदः दिवस्प्रक्ष सर्वदृक्श्वासो वाचस्पतिरयो निजः त्रिशामा सामगः सामसन्निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्त्रष्टा कुमुदः कुवलेशदः गोहितो गोपतिर्गोप्ता वृषभाक्षो विषप्रियः अनिवर्त्य निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवच्छा श्रीवासा श्रीपतिं श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः स्तानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा संकीर्तिश्चिन्न संशयः उदीर्णस्तंवर्तनचक्षुरनीशः साक्षतां स्थिरः भूषयो भूषणो भूतिर्विशाङ्को शोकनाशनः अचिश्चस्मान्नार्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरः शौरिशूरजनीश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिद्वेषविष्णुः वीर्षेऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महारथः महाजस्वा महायज्ञो महाहविः स्वस्त्य स्वस्तिप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयतां पुण्यः पुण्यकीर्तिर्नामया मनोजस्तीर्थकरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वासुवसुर्मनां हरिः सद्गतिस्सत्कर्ती सत्ता सद्भूतिं सत्परायणः सुरसेनो यदुश्रेष्ठा सन्निवासः सुयामुनः भूतवासो वासुदेवः सुवासुनिलयो नलः दर्पः दर्पहो दर्चो धुर्धरो तथां पराजितः विश्वमूर्तिं महामूर्तिं दीप्तमूर्तिरनुर्तिमान् अनैकमूर्तिरव्यक्तः शान्तमूर्तिः सनातनः एकोनैकसवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्ग सज्जनाङ्गदिः वीरः विषमः शून्यो घृताक्षीरचलश्चलः अमानी मानदो मन्यो लोकस्वामी त्रिलोकधृत् सुमेघा मेघजो धन्यः सत्यमेघाधराधरः तेजोवृषोधितधरः सर्वशस्त्रभूताम्बरः यत्प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिं चतुर्बाहुं चतुर्व्यूहः चतुरङ्गतिः चतुरात्मा चतुर्भावः सच्चतुर्देवकीदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः स्तुतन्तु स्तुतवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभसुलोचनः अर्को वासजनः कृशृङ्गी जयन्तः सर्वविजयी
सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुञ्जः पञ्चन्यः पावनोऽनिलः अमृतांशुद्भवो वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुभृतः शुद्धः शत्रुजित् श्रुतापनः न्याग्रो धुवरोस्पस्तः श्याणुरान्ध्रविशूधनः सहस्रांशी सप्तजित् सप्तैभ्यः सप्तवाहनः अमूर्तिरनधो चिन्त्यो भयकृत भयनाशनः अनुबृहत् कृशः स्थूलो गृणो महान् अधृतस्वर्धृत् स्वास्थ्य प्रज्ञांसो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणश्राम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयतां दमः अपराजितः सर्वसहो नियंतात्मा नियमो यमः सत्यवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियाहर्षः प्रियकृत् प्रीतिवर्धनः विहाय सकति ज्योतिषुरुचिः ऋतु भृग्भ्युः रविविरोचनः सूर्यः सवितां रविलोचनः अनन्तो उत भोक्ता सुखदो नैकजोऽग्रजः अनिवृष्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनं कपिलव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिमुख स्वस्ति दक्षिणः अरौद्रो कुण्डले चक्रे विक्रमोर्जितशासनः षष्टान्तिकः सप्तशः शिशिरः सर्वरीकरः अक्रूरपेशरो दक्षो दक्षिणदक्षमिणाम्बरः विद्युत्तमो वीतभयपुण्यश्रवणकीर्तनः उत्तारणोदरतिग्रह पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तः रूपोऽनन्ति श्री जितर्मन्युभयापः चतुरङ्गी चतुरागभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मादि भीमो भीमपराक्रमः आधारनिरोधाता पुष्पहासा प्रजागरः ऊर्ध्वर सत्पथाचार प्राणद प्रणव प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनं तत्त्वं ततो विदेकात्मा जन्म मृत्युजरातिगा भूर्भुवस्तवरस्तरुस्तारः सवितां प्रपितामह यज्ञो यज्ञपतिं यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्